ॐ श्रीललिता महात्रिपुरसुन्दर्यै नमः। श्रीदुर्गा सप्तशती अष्टमोऽध्यायः। ॐ नमश्चण्डिकायै ऋषिरुवाच। चण्डे च निहते दैत्ये, मुण्डे च विनिपातिते, बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः। ततः कोपपराधीनचेताशुम्भः प्रतापवान्। उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः। अद्य सर्वबलैर्दैत्या षडशीतिरुदायुधाः। कम्बूनाञ्चतुरशीतिर्निर्यान्तु स्वबलैर्वृताः। कूटिवीर्याणि पञ्चाशदसुराणाङ्कुलानि वै। शतङ्कुलानि धूम्राणान् निर्गच्छन्तु ममाज्ञया। कालकादौर्हृदा मौर्याः, कालिकेयास्थतासुराः। युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम। इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः। निर्जगाम महासैन्यसहस्रैर्बहुभिर्वृतः। आयान्तञ्चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम्। जास्वनैः पूरयामास धरणि गगनान्तरम्। ततः सिंहो महानादमतीव कृतवान् नृपा। घण्टास्वनेन तन्नादमम्बिका चोपबृंहयत्। धनुर्ज्या सिंहघण्टानान्नादापूरितदिङ्मुखा। निनादैर्भीषणैः काली जिज्ञे विस्तारितानना। तन्निनादमुपश्रुत्य दैत्यसैन्यैर्चतुर्दिशम्। देवी सिंहस्तथा काली शरोगैः परिवारिताः। एतस्मिन्नन्तरे भूपविनाशाय सुरद्विषाम्। भवायामरसिंहानामतिवीर्यबलान्विताः। ब्रह्मेश गुहविष्णोनां तथेन्द्रस्य च शक्तयः। शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकाययुः। यस्य देवस्य यद्रूपं यथा भूषणवाहनम्। तद्वदेव हि तच्चक्तिरसुरान् योद्धुमाययौ। हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः। आयाता ब्रह्मणः शक्तिर्ब्रह्माणे साभिधीयते। माहेश्वरी वृषारूढा त्रिशूलवरधारिणी। महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा। कौमारी शक्तिहस्ता च मयूरवरवाहना। योद्धुमभ्याययौ दैत्यानम्बिका गुहरूपिणी। तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता। शङ्खचक्रगदाशार्ङ्गखड्गहस्ताभ्युपाययौ। यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः। शक्तिः साप्याययौ तत्र वाराहीं बिभ्रतीतनुम्। नारसिंही नृसिंहस्य बिभ्रते सदृशं वपुः। प्राप्ता तत्र सटाक्षेपक्षिप्तनक्षत्रसंहतिः। वज्रहस्ता तथैवेन्द्री गजराजोपरिस्थिता। प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा। ततः परिवृतस्ताभिरीशानो देवशक्तिभिः। हन्यन्तामसुराः शीघ्रं मम प्रीत्याः चण्डिकाम्।
ततो देवी शरीरात् विनिष्क्रांताति चंडिका शक्तिरत्युग्रा शिवा शतनिनादिनी साचाहधूम्रजटिलमीशानमपराजिता दूतत्वं गच्छ भगवन्पार्श्वं शुंभनिशुंभयोः ब्रूहि शुंभनिशुंभं च दानवावतिगर्वितौ एचान्येदानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतान् देवाः सन्तु हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छता बलावलेपाधत चेत् भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तुमच्छिवाः पिशिते नवः यतो नियुक्तो दौत्येन तया देव्या शिवस्वयं शिवदूतीति लोकेऽस्मिंस्ततः साख्यातिमागता तेऽपि श्रुत्वा वचो देव्या शर्वाख्यातं महासुराः अमर्षा पूरिता जग्मुर्यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे शरशक्तिवृष्टिभिः ववर्षुरुद्धतामर्षास्तान् देवी ममरारयः सा च तान् प्रहितान् बाणाञ्छूलशक्तिपरश्वधान् चिच्छेदलीलयाद्भातधनुर्मुक्तैर्महेशुभिः तस्याग्रतस्तथा काली शूलपातविदारितान् खट्वांगपोथितांश्चारीन् कुर्वती व्यचरत्तदा कमण्डलुजलाक्षेपहतवीर्यान् हतौजसः ब्रह्माणि चाकरोच्छत्रून् येन येन स्म धावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्याञ्जघानकौमारी तथा शक्त्यातिकोपना ऐन्द्रीकुलिशपातेन शतशो दैत्यदानवाः पेतुर्विदारिताः पृथ्व्यां रुधिरौघप्रवर्षिणः तुण्डप्रहारविध्वस्ता दंष्ट्राग्रक्षतवक्षसः वाराहमूर्त्या नृपतंश्चक्रेण च विदारिताः नखैर्विदारितांश्चान्यान् भक्षयन्ति महासुरान् नारसिंही च चाराजौ नादापूर्णदिगन्तरा चण्डाट्टहासैरसुराः शिवदूत्यभिधूषिताः पेतः पृथिव्यां पतितास्तांश्च खादाथ सा तदा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्नेषुर्देवारिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यान् तत्प्रमाणो महासुरः युयुधे स गदा पाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्री स्ववज्रेण रक्तबीजमताडयत् कुलिशेना हतस्याशु बहु शुश्रावशोणितम् समुत्तस्तुस्ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जाताः सहस्रशः
वैष्णवी समरे चैनं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्री तमसुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुधिरस्रावसंभवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् स चापि गदया दैत्यः सर्वा एवाहनत् पृथक् मातृ कोपसमाविष्टो रक्तबीजो महासुरः तस्या हतस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौगस्तेनासञ्चतशोऽसुराः तैश्चासुरासृक्सम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत्ततो देव भयमाजग्मरुत्तमम् तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरम् उवाच कालीन् चामुण्डे विस्तीर्णं वदनं कुरु मच्चस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानेन वेगिना भक्षयन्ती च ररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजघानतम् मुखेन काली जगृहे रक्तबीजस्य शोणितम् ततो सा वा जघानाथ गदया तत्र चण्डिकाम् न चास्यावेदनाञ्चक्रे गदापातोल्पिकामपि तस्या हतस्य देहात्तु बहु शुश्रावशोणितम् यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता एष्य रक्तपातान्महासुराः तांश्चखादाथ चामुण्डा पपौ तस्य च शोणितम् देवी शूलेन वज्रेण बाणैरसिभिर्वृष्टिभिः जघानरक्तबीजन्तं चामुण्डापीतशोणितम् सपपातमही पृष्टे शस्त्रसङ्घसमाहतः नीरक्तश्च महीपालरक्तबीजो महासुरः ततस्ते हर्षमतुलमवापुस्त्रिदशा नृपा तेषां मातृगणो जातो ननर्ता शृङ्मदोद्धतः स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे देवी महात्मे अष्टमः श्रीजगदम्बार्पणमस्तु।